गुरुब्रह्मः गुरुष्णु गुरुर्देो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः श्रीमत्परब्रह्मगुरुं स्मरामि गुरुं नमः श्रीमत् परब्रह्मगुरुं यजा श्रीमत्परब्रह्मगुरुं भजामि ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिम् द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्षम् एकं नित्यं विमलमचलं साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं नमामि नित्यं शुद्धं निरावासं निराकारं निरञ्जनं नित्यबोधं चिदानन्दं सद्गुरुं तं नमाम्यहम् ॐ श्री साईनाथाय नमः लक्ष्मीनारायणाय नमः ॐ कृष्णरामशिवमारुत्यादिरूपाय नमः ॐ शेषशायिने नमः ॐ तटशिलधिवासिने नमः ॐ भक्तहृदालयाय नमः ॐ सर्वहन्निलयाय नमः ॐ भूतावासाय नमः ॐ भूतभविष्यद्भाववर्जिताय नमः ॐ कालातीताय नमः ॐ ओम्काल कालाय नमः ॐ कालकालाय नमः ॐ कालदर्पदमनाय नमः ॐ मृत्युञ्जयाय नमः ॐ अमर्त्याय नमः ॐ मर्त्याभयप्रदाय नमः ॐ जीवाधाराय नमः ॐ सर्वाधाराय नमः ॐ भक्तावसनसमर्थाय नमः ॐ भक्तावनप्रतिज्ञाय नमः ॐ अन्नवस्त्रदाय नमः ॐ आरोग्यक्षेमदाय नमः ॐ धनमाङ्गल्यप्रदाय नमः ॐ हृदिसिद्धिदाय नमः ॐ पुत्र त्र मित्र बंधुदाय नमः ॐ योगक्षेमवहाय नमः ॐ आपद्बन्धवाय नमः ॐ मार्गबन्धवे नमः ॐ भुक् ती मुक्ति मुक्तिस्वर्गापवर्गदाय नमः ॐ प्रियाय नमः ॐ प्रीतिवर्धनाय नमः ॐ अन्तर्यामिणे नमः ॐ सच्चिदात्मने नमः ॐ नित्यानन्दाय नमः ॐ परमसुखदाय नमः ॐ परमेश्वराय नमः परब्रह्मणे नमः ॐ परमात्मने नमः ॐ ज्ञानस्वरूपिणे नमः ॐ जगत्पित्रे नमः भक्तानां मातृधातृपितामहाय नमः ॐ भक्ताभयप्रदाय नमः ॐ भक्तपरादीनाय नमः ॐ भक्तानुग्रहकातराय नमः ॐ शरणागतवत्सलाय नमः ॐ भक्तिशक्तिप्रदाय नमः ॐ ज्ञानवैराग्यदाय नमः ॐ प्रेमप्रदाय नमः संशय पाप कर्म कराय नमः ॐ काय नमः ॐ कर्मध्वंसिने नमः ॐ शुद्धसत्त्वस्थिताय नमः ॐ गुणात्मने नमः ॐ गुणाय नमः ॐ पराक्रमाय नमः ॐ जैने नमः ॐ दुर्धर्षाक्षोभ्याय नमः ॐ अपराजिताय नमः ॐ त्रिलोकेषु अभिघातगतये नमः ॐ अशक्यरहिताय नमः शक्तिमूर्तये नमः ॐ स्वरूपसुन्दराय नमः ॐ सुलोचनाय नमः ॐ बहुरूपविश्वमूर्तये नमः ॐ अरूपाव्यक्ताय नमः ॐ अचिन्त्याय नमः ॐ सूक्ष्माय नमः सर्वान्तर्यामिणे नमः ॐ मनोवागतीताय नमः ॐ प्रेममूर्तये नमः ॐ सुलभदुर्लभाय नमः ॐ असहायसहायाय नमः दीनबन्धवे नमः ॐ सर्वभारभृते नमः ॐ अकर्मानेककर्मसुकर्मिणे नमः ॐ पुण्यश्रवणकीर्तनाय नमः ॐ तीर्थाय नमः ॐ वासुदेवाय नमः ॐ शगतये नमः ॐ सत्परायणाय नमः ॐ लोकनाथाय नमः